माधवनिदानं प्रथमोऽध्यायः पञ्चनिदानलक्षणम्। प्रणम्य जगदुत्पत्तिस्थितिसंहारकारणं स्वर्गापवर्गयोर्द्वारं त्रैलोक्यशरणं शिवम्। नानामुनीनां वचनैरिदानीं समासतः सद्भिषजान्नियोगात् सोपद्रवारिष्टनिदानलिङ्गो निबध्यते रोगविनिश्चयोऽयम्। नानातन्त्रविहीनानां भिषजामल्पमेधसां सुखं विज्ञातुमातङ्कमयमेव भविष्यति। निदानं पूर्वरूपाणि रूपाण्युपशयस्तथा सम्प्राप्तिश्चेति विज्ञानं रोगाणां पञ्चधा स्मृतम्। निमित्तहेत्वायतनप्रत्युत्थानकारणैः निदानमाहुः पर्यायैः प्राग्रूपं येन लक्ष्यते। उत्पित्सुरामयो दोषविशेषेणानधिष्ठितः लिङ्गमव्यक्तमल्पत्वाद् व्याधीनां तद्यथा यथम्। तदेव व्यक्ततां यातं रूपमित्यभिधीयते। संस्थानं व्यञ्जनं लिङ्गं लक्षणं चिह्नमाकृतिः। हेतुव्याधिविपर्यस्तविपर्यस्तार्थकारिणाम् औषधान्नविहाराणामुपयोगं सुखावहं विद्यादुपशयं व्याधेः स हि सात्म्यमिति स्मृतः। विपरीतोऽनुपशयो व्याध्यसात्म्याभिसंज्ञितः। यथा दुष्टेन दोषेण यथा चानुविसर्पता निर्वृत्तिरामयस्यासौ सम्प्राप्तिर्जातिरागतिः। संख्याविकल्पप्राधान्यबलकालविशेषतः सा भिद्यते यथात्रैव वक्ष्यन्तेष्टौ ज्वरा इति। दोषाणां समवेतानां विकल्पंशांशकल्पना स्वातन्त्र्यपारतन्त्र्याभ्यां व्याधेः प्राधान्यमादिशेत्। हेत्वादिकार्त्स्न्यावयवैर्बलाबलविशेषणं नक्तन्दिनर्तुभुक्तांशैर्व्याधिकालो यथामलम्। इति प्रोक्तो निदानार्थः स व्यासेनोपदेक्ष्यते। सर्वेषामेव रोगाणां निदानं कुपितामलाः तत्प्रकोपस्य तु प्रोक्तं विविधाहितसेवनम्। निदानार्थकरो रोगो रोगस्याप्युपजायते तद्यथा ज्वरसन्तापाद् रक्तपित्तमुदीर्यते। रक्तपित्ताज्ज्वरस्ताभ्यां शोषश्चाप्युपजायते। प्लीहाभिवृद्ध्या जठरं जठराच्छोथ एव च। हर्षोऽभ्यो जाठरं दुःखं गुल्मश्चाप्युपजायते। प्रतिश्चायादथो कासः कासात् सञ्जायते क्षयः। क्षयो रोगस्य हेतुत्वे शोषश्चाप्युपजायते। ते पूर्वं केवला रोगाः पश्चात् हेत्वर्थकारिणः। कश्चिद् हि रोगो रोगस्य हेतुर्भूत्वा प्रशाम्यति न प्रशाम्यति चाप्यन्यो हेतुत्वं कुरुतेऽपि च। एवं कृच्छ्रतमानॄणां दृश्यन्ते व्याधिसङ्कराः। तस्मात् यत्नेन सद्वैद्यैरिच्छद्भिः सिद्धिमुद्धतां ज्ञातव्यो वक्ष्यते योऽयं ज्वरादीनां विनिश्चयः। इति पञ्चनिदानलक्षणं समाप्तम्।